घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण। नमोऽस्तु ते ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण। नमोऽस्तु ते ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण। नमोऽस्तु ते ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण। नमोऽस्तु ते ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण। नमोऽस्तु ते ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टा। सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवाः। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाच्छयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाच्छयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवः। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति। ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो। सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवः। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवः। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवः। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवः। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव। लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसा प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। ॐ घण्टाकर्णो महावीरः सर्वव्याधिविनाशकः। विस्फोटकभयं प्राप्ते रक्ष रक्ष महाबलः। यत्र त्वं तिष्ठसे देव लिखितोऽक्षरपङ्क्तिभिः। रोगास्तत्र प्रणश्यन्ति वातपित्तकफोद्भवा। तत्र राजभयं नास्ति यान्ति कर्णे जपाक्षयं। शाकिनी भूतवेताला राक्षसाः प्रभवन्ति नो। नाकाले मरणं तस्य न च सर्पेण दश्यते। अग्निचौरभयं नास्ति ॐ ह्रीं श्रीं घण्टाकर्ण नमोऽस्तु ते। ॐ नरवीर ठा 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 स्वाहा। नमो अरिहन्ताणं नमो अरिहन्ताणं नमो अरिहन्ताणं। ॐ शान्ति शान्ति शान्तिः।